वामदेवाय च वास्तुपाय च ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमः ताम्राय च रुणाय च नमः शंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे बधाय च दूरे बधाय च नमो अन्त्रे च हनीयसे च नमो यक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमो शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीत्याय च कोल्याय च नमः कार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च